या श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री गुरुभ्यो नमः. Okay, hi Shri Prada. So tell about yourself. Ma'am, my name is Shri Prada. My parents' names are Divya and Shrikant. Okay, And I'm performing for the Shraddha module test. very good. So we'll start. So we'll Yes, start ma'am. with chapter 1. Okay. युधामन्युश्च विक्रान्तः युद्धामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अनन्तविजयं राजा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदौ द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते Come again. ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतां समवेतान् कुरूनिति तत्र पश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति न काङ्क्षे एतत्कृष् विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालासम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यवार्ष्णेय अपि त्रैलोक्यराजस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रन्नः का प्रीति स्या जनार्दन पापमेवाश्रयेदस्यां हत्वेतानाततायिनः तस्मान्नार्हं वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान्
स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापदस्मान् निवर्तितुं। कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रिषु दुष्टाष्टु वार्ष्णेय जायते वर्णसङ्करः सरको सरक् सङ्करो नरकायेव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकः क्रियाः यदि दोषे मामप्रतीकारम् यदि मामप्रतीकारं यदि मामप्रतीकारं अशस्त्रम् यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः धार्तराष्ट्रान् रणे हन्युः। You tell again. यदि मामप्रतीकारम्, you start again. यदि मामप्रतीकारम् शस्त्रपाणयः योधु Or you start from aho bata mahat papam. Aho bata mahat papam. अहो महत्पापं कर्तुं व्यवसिता वयं यत्र यद्राजयस्सुखलोभेन हन्तुं स्वजनमुद्यता यदि यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। सञ्जय उवाच एव मुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। Complete. Om Tat Saditi. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। Okay. Mama yonishu ka. Sorry. Mama yonirmahad brahma. मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता अहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययं तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जय अप्रकाशो प्रवृत्तिश्च प्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयं याति देहभृत् तदुत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादो मोहो तमसः भवतो ज्ञानमेव च।
अ, हाँ? ऊर्ध्वम् ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणनेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्ममृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन्गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चेतान् त्रीन्गुणान् निवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखः ब्रह्मणो हि सुखः प्रतिष्ठाहम् ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। यू स्टार्ट 17 आ? यू स्टार्ट 17 अथ सप्तदशोऽध्यायः अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः दाक्षिण्यन्तः आहारस्त्वपि शरीरस्थं सर्वस्य भूतग् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदादानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः तस्या स्निग्धा स्थिरा हृदयाः आहारा सात्विकप्रियाः कट्वं ललवनात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्ठाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदुष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठ तय्यज्ञं विद्धि राजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते दैवद्विजगुरूपाज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते श्रद्धया अनुद्वेगक परया तप्तम् श्रद्धया श्रद्धया परया परया तप्तम् श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारं सत्कारमानपूजार्थं तपस्येन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं सात्विकं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवैज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणास्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृतया यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां यज्ञे तपसि तदित्यनभिसन्धाय दाने च यज्ञे य- तपसि दाने हम्म, स्थितिः सदिति चोच्यते ब्रह्म चैव तदर्थीयं सदित्येवाभिधीयते सदित्येवाभिधीयते
अश्रद्धया हुतं दत्तं तपस्तत्त्रिविधं नरैः तपस्तत्कृतं च यत् असदित्युच्यते भारत न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। Why are you feeling so tensed? No need to feel tensed. First chapter, memory was good, but the couple of pronunciation mistakes are there. You note down, you take a pen and paper. Seventh shloka. You said asmakantu visishtaye. I mean, mahapranam cheppavu akkada. That is only visishta. There is no mahaprana. Okay. One thing is that 27th shloka. Tell again. Shvashuran suhrudaschaiva. श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थितान् Tan samikshasa kaunteyaha. Visarga undi akkada. Okay. And 35th shloka. You tell again. Etan nahantum ichhami. Etan nahantum ichhami. एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यवार्ष्णेय हेतु मही कृते। Api trailokya rajyasya. You made this mistake before also. Anyways, that etanna hantu, that na kinda navattu clear ga cheppali. Your ante flatten అయిపోతుంది. etanna hantu michhami. You stressing కొంచెం ఇస్తే బాగుంటుంది. That one and api trailokya rajyasya, not varshneya. Okay. And you repeat, you tell 36th shloka again. Nihatyadharta rashtraannaha. निहत्य धार्तराष्ट्रान्नः का प्रीति स्या जनार्दन पापमेवाश्रयेदस्यां हत्वेतानाततायिनः। Here two mistakes. See, ka preeti syat janardana, not preeti. Dirgam ledu. Tiki dirgam ledu. Ka preeti syat janardana. One thing. You tell again. Papamevashraye. पापमेवाश्रयेदस्यां Dasman. Papamevashraye dasman. Dasyam you're saying. Okay. That one correction. And 39th shloka. You tell that katham nagneyam asmabhihi. कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। Okay. Now you told correctly. Earlier some mistake you made. 41. You tell that adharma bhibhavat Krishna. अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रिषु दुष्टाशु वार्ष्णेय Strishu. That is strishu, not strishu. Stri ante lady kada. So strishu. That means that talking about plural. Strishu dushtasu varshneya. So that dirgham you have missed there. So these are the mistakes in the first chapter. And you said first eva mukta arjuna, but again you corrected yourself. So that's fine. And 14th chapter there were no mistakes. And 17th, 21, yettu pratyupakarartham. So you said yettu అని చెప్పాలి. Okay, తాకింద తావత్తుంది. Yattu pratyupakarartham. Okay. And 23rd, Om tatsaditi nirdeshaha brahmanastrividha smrutaha. You said brahmanastrividha smrutaha. Okay. There's that dirgham is not there. And 28th shloka. You tell that ashraddhaya hutam dattam. 28 अश्रद्धया हुतं तपस्तत्त्रिविधं नरैः Tapastaptam kritam chayat. Tapastattrividham narahi is in 17th shloka. Don't get confused.
Shraddhaya paraya taptam tapastat trividham naraihi is in 17th. Here, Ashraddhaya hutam dattam tapastaptam kritanchayat. Got it? See here, taptam, because of this similarity, taptam and dattam. Because of that, there is a possibility that we are mixing up. So don't, be little cautious, okay? 28th shloka, that thing. Okay. So otherwise, all good. Just make these corrections, okay? Pronunciation is good and your memory is also fine. Don't feel tensed. Be confident. Because the more you are confident, the more correctly you will tell. The secret is confidence only. Okay. Once you start feeling tense, we make mistakes. So even whatever we know also, we end up telling wrongly. So try to maintain that confidence. Okay. Yeah. Bye, Ma. All the best. Yeah.